संस्कृत भाषा भारतीय भाषाओं की जननी है। वेद, वेदांग, उपनिषद, पुराण आदि समस्त का ज्ञान संस्कृत भाषा में ही विद्यमान है। भारतीय संस्कृति का विराट स्वरूप एवं उदात्त विचार संस्कृत भाषा की ही देन है। आज के इस आधुनिक युग में संस्कृत भाषा का महत्व प्रतिपादित किया जा चुका है। कंप्यूटर के लिए भी सबसे उपयुक्त भाषा के रूप में संस्कृत भाषा को ही विभिन्न संस्थानों द्वारा अनुसंधान किया जा रहा है। इसकी वैज्ञानिकता भी प्रमाणित की जा चुकी है। आज के इस युग में यह आवश्यक है कि भारत का हर नागरिक संस्कृत भाषा का ज्ञान प्राप्त करे। जैसा कि हम और आप जानते हैं, अन्य भाषाओं में से संस्कृत भाषा सबसे दिव्य और मधुर है। यह भाषा प्राचीन है, परंतु इसका प्रयोग आज के भी युग में किया जा रहा है। संस्कृत भाषा हम अपने नित्य जीवन में बड़ी सरलता पूर्वक से कर सकते हैं। संस्कृत संभाषण और भी सरल एवं सहज है। आप भी अपने थोड़े से प्रयास से संस्कृत संभाषण का प्रयोग कर सकते हैं। तो चलिए आज हम और आप संस्कृत सीखें। मैं आप सभी लोगों का हार्दिक स्वागत करती हूँ। किसी भी भाषा में संभाषण का आरंभ परिचय से होता है। संस्कृत भाषा में परिचय किस तरह किया जाता है, ये हम आज यहाँ सीखेंगे। नमो नमः। नमो नमः। सर्वेषां स्वागतम्। संस्कृतम् अत्यंतं सरला भाषा। संस्कृतेन संभाषणम् इतोपि सरलम्। वयं सर्वे अपि स्वल्पेन प्रयत्नेन नित्यजीवने संस्कृतस्य उपयोगं कर्तुं शक्नुमः। आगच्छन्तु वयम् इदानीं संस्कृत संभाषणस्य अभ्यासं कुर्मः। मम नाम विश्वासः। मम नाम विश्वासः। भवतः नाम किम्? मम नाम उदयनः। उत्तमम्। मम नाम विश्वासः। भवतः नाम किम्? मम नाम श्रेयः। भवतः नाम किम्? मम नाम शशिधरः। उत्तमम्। मम नाम विश्वासः। भवत्याः नाम किम्? मम नाम प्रिया। भवत्याः नाम किम्? मम नाम शांतला। मम नाम श्रीलक्ष्मी। भवतः नाम किम्? मम नाम सुधीरः। मम नाम मुनिरः। मम नाम प्रशान्तः। भवत्याः नाम किम्? मम नाम गीता। मम नाम चंद्रिका। मम नाम महादेवी। भवतः नाम किम्? मम नाम मनुनाथः। मम नाम बिन्दुशेखरः। मम नाम नितिशः। उत्तिष्ठतु, उत्तिष्ठतु, पृच्छतु। भवतः नाम किम्? भवतः नाम किम्? मम नाम शशिधरः। भवतः नाम किम्? मम नाम उदयनः। उत्तमम्। उपविशतु। उत्तिष्ठतु, उत्तिष्ठतु, पृच्छतु। भवत्याः नाम किम्? भवत्याः नाम किम्? मम नाम श्रीलक्ष्मी। भवत्याः नाम किम्? मम नाम प्रिया। उत्तमम्। उत्तिष्ठतु, पृच्छतु। भवत्याः नाम किम्? मम नाम पंकजा। भवत्याः नाम किम्? मम नाम राजलक्ष्मी। बहु समीचीनम्। भवतः नाम किम्? मम नाम उदयनः। भवत्याः नाम किम्? मम नाम प्रिया। भवतः नाम किम्? मम नाम सुधीरः। भवत्याः नाम किम्? मम नाम गीता। भवतः नाम, भवत्याः नाम। उत्तिष्ठतु, उत्तिष्ठतु, पृच्छतु। भवत्याः नाम किम्? भवत्याः नाम किम्? मम नाम प्रिया। भवतः नाम किम्? भवतः नाम किम्? मम नाम उदयनः। उत्तमम्। पृच्छतु, पृच्छतु। भवत्याः नाम किम्? मम नाम गीता। भवतः नाम किम्? मम नाम सुधीरः। उत्तमम्।
भवतः नाम शशिधरः मम नाम किम् भवतः नाम विश्वासः मम नाम किम् संस्कृतेन कथं परिचयः करणीयः इति भवन्तः ज्ञातवन्तः अब आप लोग जान गए होंगे कि किसी पुरुष से प्रश्न पूछने पर भवतः नाम किम् कहकर पूछते हैं यही प्रश्न किसी महिला से पूछने पर भवत्याः नाम किम् कहकर पूछते हैं इसी प्रश्न का उत्तर मम नाम बोलकर अपना नाम बताते हैं अब मैं आप में से बैठे हुए किसी एक पुरुष से पूछती हूं भवतः नाम किम् अति उत्तम अब मैं आप में से किसी एक महिला से पूछती हूं भवत्याः नाम किम् बहुत सुंदर अब हम आगे बढ़ेंगे उत्तिष्ठतु आगच्छतु उत्तिष्ठतु आगच्छतु सः उदयनः सः उदयनः सः शशिधरः सः शशिधरः सः कः सः उदयनः सः कः सः शशिधरः तवम् अभिनयं कुर्वन्तु वदन्तु सः रामकृष्णः सः कः सः रामकृष्णः सः राजेन्द्रप्रसादः सः कः सः राजेन्द्रप्रसादः सः अम्बेडकरः सः कः सः अम्बेडकरः कः अम्बेडकरः सः अम्बेडकरः कः राजेन्द्रप्रसादः सः राजेन्द्रप्रसादः उत्तमम् उत्तिष्ठतु आगच्छतु भवत्याः नाम किम् मम नाम प्रिया सा प्रिया सा प्रिया सा शारदा देवी सा शारदा देवी सा का सा प्रिया सा का सा शारदा देवी का प्रिया सा प्रिया का शारदा देवी सा शारदा देवी सा महादेवी सा का सा महादेवी सा चंद्रिका सा का सा चंद्रिका का चंद्रिका सा चंद्रिका तत् फलम् तत् फलम् तत् पुस्तकम् तत् पुस्तकम् तत् कृष्णफलकम् तत् कृष्णफलकम् तत् किम् तत् कृष्णफलकम् तत् किम् तत् फलम् तत् किम् तत् पुस्तकम् किम् पुस्तकम् तत् पुस्तकम् किम् फलम् तत् फलम् किम् कृष्णफलकम् तत् कृष्णफलकम् सः मञ्जुनाथः सः मञ्जुनाथः एषः उदयनः एषः मञ्जुनाथः सः उदयनः एषः मञ्जुनाथः सः उदयनः सः यतीशः एषः श्रेयसः सः कः एषः कः एषः श्रेयसः उत्तमम् सः अम्बेडकरः एषः शशिधरः सः अम्बेडकरः एषः शशिधरः एषः गणेशः एषः कः एषः कः उत्तमम्
सह कह एषः यतीशः सह कह एषः प्रशान्तः। इन शब्दों का अर्थ भी आप जान ही गए होंगे। दूर वाले पुरुष के लिए सह और पास वाले पुरुष के लिए एषः करके बोलेंगे। सा राजलक्ष्मी ही, सा राजलक्ष्मी ही, एषा प्रिया, सा प्रिया, एषा राजलक्ष्मी ही, सा शारदा देवी, सा का सा शारदा देवी, एषा शांतला, एषा का एषा शांतला। उत्तमम्। सा का एषा पंकजा, सा का एषा महादेवी। बहु समीचीनम्। इसी प्रकार दूर खड़ी महिला के लिए सा और समीप खड़ी महिला के लिए एषा शब्द का प्रयोग करेंगे। तत् कृष्ण फलकम्। तत् किम्? तत् कृष्ण फलकम्। तत् कृष्ण फलकम्, एतत् पुस्तकम्, एतत् कृष्ण फलकम्, तत् पुस्तकम्, एतत् कृष्ण फलकम्, तत् पुस्तकम्, एतत् पुष्पम्, एतत् किम्, एतत् पुष्पम्, एतत् किम्, एतत् पुष्पम्। उत्तमम्। इदानीम् अहम् एकम् एकम् वस्तु दर्शयामि, एतत् किम् पृच्छामि। उत्तरं वदन्तु। उपनेत्रम्। एतत् किम्? तत् उपनेत्रम्। कंकतम्। एतत् किम्? तत् कंकतम्। फेनकम्। फेनकम्। एतत् किम्? तत् फेनकम्। पर्णम्। एतत् किम्? तत् पर्णम्। इसी प्रकार दूर रहने किसी वस्तु के लिए तत् तथा पास रहने किसी वस्तु के लिए एतत् शब्द का प्रयोग करेंगे। एषः करदीपः। एषः कः? सः करदीपः। चषकः। एषः कः? सः चषकः। घटी। एषा का? सा घटी। एषा सरस्वती। एषा का? सा सरस्वती। एषा का? सा सरस्वती। इदानीं भवन्तः एकम् एकम् वस्तु दर्शयतु, एतत् किम्, एतत् किम् पृच्छतु, पृच्छतु। एतत् किम्? तत् युतकम्। एतत् किम्? तद् मुखम्। एतत् किम्? तत् धनम्। एतत् किम्? तत् कंकणम्। एतत् किम्? तत् तिलकम्। एतत् किम्? तत् करवस्त्रम्। एतावत् पर्यन्तं वयं सः एषः, सा एषा, तत् एतत् एतेषां शब्दानां अभ्यासं कृतवन्तः। एतेषाम् उपयोगः कथं करणीयः इत्यपि भवन्तः ज्ञातवन्तः। फलम्। फलम् अस्ति, फलं नास्ति। लेखनी अस्ति, लेखनी नास्ति। चषकः अस्ति, जलं नास्ति, नास्ति, जलं नास्ति। धनस्यूतः, धनस्यूतः अस्ति, धनं नास्ति, धनं नास्ति। बुद्धिः
नास्ति बुद्धिः अस्ति बुद्धिः अस्ति अस्ति नास्ति कृष्णफलकम् अस्ति पुस्तकम् अस्ति कृष्णफलकम् अत्र अस्ति पुस्तकम् तत्र अस्ति कृष्णफलकम् अत्र अस्ति पुस्तकम् तत्र अस्ति पुस्तकम् अत्र अस्ति कृष्णफलकम् तत्र अस्ति रामकृष्णः तत्र अस्ति रामकृष्णः कुत्र अस्ति बालगंगाधर तिलकः कुत्र अस्ति राजेन्द्र प्रसादः कुत्र अस्ति अम्बेडकरः कुत्र अस्ति उत्तमम् आसन्दः तत्र अस्ति आसन्दः कुत्र अस्ति सरस्वती कुत्र अस्ति उत्तमम् दिनकरः कुत्र अस्ति दिनकरः तत्र अस्ति दिनकरः अत्र अस्ति उदयनः अत्र अस्ति दिनकरः कुत्र अस्ति दिनकरः अत्र अस्ति उत्तमम् श्रेयसः कुत्र अस्ति श्रेयसः अत्र अस्ति शांतला कुत्र अस्ति शांतला अत्र अस्ति चंद्रिका कुत्र अस्ति चंद्रिका अत्र अस्ति राजेश्वरी कुत्र अस्ति राजेश्वरी अत्र अस्ति इंदुशेखरः कुत्र अस्ति इंदुशेखरः अत्र अस्ति उपनेत्रं कुत्र अस्ति उपनेत्रं अत्र अस्ति कुत्र अस्ति अत्र अस्ति बहु समीचीनं लेखनी कुत्र अस्ति लेखनी अत्र अस्ति युतकं कुत्र अस्ति युतकं अत्र अस्ति धनं कुत्र अस्ति धनं अत्र अस्ति समीचीनं कंकणं कुत्र अस्ति कंकणं अत्र अस्ति कंठहारः कुत्र अस्ति कंठहारः अत्र अस्ति तिलकं कुत्र अस्ति तिलकं अत्र अस्ति करवस्त्रं कुत्र अस्ति करवस्त्रं अत्र अस्ति धनस्यूतः कुत्र अस्ति धनस्यूतः अत्र अस्ति घटी कुत्र अस्ति घटी अत्र अस्ति घटी अत्र अस्ति घटी कुत्र अस्ति घटी अत्र अस्ति बहु समीचीनम् सरस्वती तत्र अस्ति जवनिका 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 तत्र अस्ति जवनिका कुत्र अस्ति जवनिका तत्र अस्ति उदयनः अत्र अस्ति वायुः सर्वत्र अस्ति वायुः कुत्र अस्ति वायुः सर्वत्र अस्ति भगवान् सर्वत्र अस्ति भगवान् कुत्र अस्ति भगवान् सर्वत्र अस्ति प्रकाशः कुत्र अस्ति प्रकाशः सर्वत्र अस्ति आकाशः कुत्र अस्ति आकाशः सर्वत्र अस्ति चषकः चषकः अस्ति चषकः अत्र अस्ति जलं नास्ति जलं अन्यत्र अस्ति अत्र नास्ति अन्यत्र अस्ति जलम् अन्यत्र अस्ति भवतः मित्रं कुत्र अस्ति मम मित्रं अन्यत्र अस्ति उत्तमं भवतः वाहनं कुत्र अस्ति मम वाहनं अन्यत्र अस्ति भवत्याः पुत्री कुत्र अस्ति मम पुत्री अन्यत्र अस्ति भवत्याः पतिः कुत्र अस्ति मम पतिः अन्यत्र अस्ति भवत्याः सखी कुत्र अस्ति मम सखी अन्यत्र अस्ति उत्तमं जलं कुत्र अस्ति जलम् अन्यत्र अस्ति अन्यत्र अस्ति पुरुषाः पुरुषाः एकत्र उपविशन्ति पुरुषाः एकत्र उपविशन्ति महिलाः एकत्र उपविशन्ति महिलाः
एकत्र उपविशन्ति इदानीं अहं वदामि अभिनयं करोमि भवन्तः अपि वदन्तु अभिनयं कुर्वन्तु अत्र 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 तत्र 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 कुत्र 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 सर्वत्र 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 अन्यत्र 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 एकत्र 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 अत्र तत्र कुत्र सर्वत्र अन्यत्र एकत्र अब तक हम इन शब्दों को समझ चुके हैं अब हम आपको एक सुभाषित सुनाएंगे सुभाषित का संस्कृत साहित्य में अपना ही एक स्थान है जिनमें महापुरुषों के आदर्श निहित होते हैं तो सुनिए एक सुभाषित और उसको समझने का थोड़ा सा प्रयास कीजिए संस्कृत साहित्य सुभाषितानां नितराम वैशिष्ट्यम अस्ति सुष्टु भाषितम सुभाषितम उत्तमं वचनमेव सुभाषितम अपारः जीवनानुभवः सुभाषितेषु निहितः भवति वयम् इदानीं एकं संस्कृत सुभाषितं शृणुमः उद्यमेनैव सिद्ध्यन्ति कार्याणि न मनोरथैः नहि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः उद्यमेनैव सिद्ध्यन्ति कार्याणि न मनोरथैः नहि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः वयम् इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवमस्ति मनुष्यः प्रयत्नं न करोति चेत् किमपि फलं न सिद्ध्यति केवलं इच्छाः सन्ति चेत् कार्यं न सिद्ध्यति सिंहः अत्यन्तं बलवान् अस्ति सः मृगराजः अस्ति तथापि सिंहः प्रयत्नं करोति चेदेव आहारं प्राप्नोति मृगः आगत्य स्वयमेव सिंहस्य मुखे न पतति एवमेव प्रयत्नं न कुर्मः चेत् किञ्चिदपि फलं न सिद्ध्यति वयमपि अवश्यं प्रयत्नं कुर्मः तात्पर्य प्रयत्न से मनुष्य का काम फलता है इच्छा मात्र से कुछ नहीं प्राप्त होता जिस प्रकार सिंह कितना भी बलवान हो परंतु अपना पेट भरने के लिए उसे प्रयत्न करना ही पड़ता है अहम् इदानीं एकां कथां वदामि लघु कथा सरला कथा अस्ति संस्कृतेन कथा श्रवणेन भाषाभ्यासः शीघ्रं भवति भवन्तः सावधानेन कथां शृण्वन्तु एकः काकः अस्ति सः काकः तृषितः अस्ति तस्य बहु पिपासा भवति जलं पातव्यम् इति इच्छा भवति काकः जलस्य अन्वेषणं करोति अत्र पश्यति तत्र पश्यति सर्वत्र पश्यति कुत्रापि जलं नास्ति काकः अग्रे अग्रे गच्छति दूरे एकं घटं पश्यति काकस्य बहु संतोषः भवति सः घटस्य समीपं गच्छति घटस्य उपरि उपविशति पश्यति घटे जलम् अस्ति किन्तु स्वल्पं जलम् अस्ति
काकः जलं पातुं न शक्नोति, किं करोमि इति चिन्तयति। सः काकः बुद्धिमान् अस्ति। सः अन्यत्र गच्छति, शिलाखण्डम् आनयति, घटे पूरयति, पुनः गच्छति, शिलाखण्डम् आनयति, पूरयति। एवमेव बहुवारं करोति, जलम् उपरि उपरि आगच्छति, जलं बहिः आगच्छति। काकस्य बहु सन्तोषः भवति, सः जलं पिबति, आनन्देन जलं पिबति, अनन्तरं ततः दूरं गच्छति। काकः चतुरः अस्ति खलु? चतुरः काकः। Thank you.